मौनौ व्याख्या प्रकटित परब्रह्मतत्त्वं युवानम् वर्षिष्ठान्तेव सदृशि गणैरावृतं ब्रह्मनिष्ठैः। आचार्येन्द्रं करकलितचिन्मुद्रमानन्दरूपम् स्वात्मा रामं मुदितवदनं दक्षिणामूर्तिमीडे। विश्वं दर्पणदृश्यमाननगरीतुल्यं निजान्तर्गतम् पश्यन्नात्मनि मायया बहुरिवोद्भूतं यदा निद्रया। यः साक्षात् कुरुते प्रबोध समये स्वात्मानमेवाद्वयम् तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। बीजस्यान्तरिवाङ्गुरोर्जगदिदं प्राङ्निर्विकल्पं पुनः मायाकल्पितदेशकालकलना।